हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaaya. श्रीमन्नारायणीयं दशकं 29 श्लोका 3 का त्वं मृगाक्षि का त्वं मृगाक्षि विभजस्व सुधाम् इमाम् विभजस्व सुधाम् इमाम् इति का त्वं मृगाक्षि विभजस्व सुधाम् इमामिति का त्वं मृगाक्षि विभजस्व सुधाम् इमामिति आरूढरागविवशान् अभियाचितः अमून् अभियाचितोमून् आरूढरागविवशान् अभियाचितोमून् का त्वं मृगाक्षि विभजस्व सुधामिमामिति आरूढरागविवशान् अभियाचितोऽपि विश्वस्यते मयि कथं कुलटा अस्मि दैत्या विश्वस्यते मयि कथं कुलटास्मि दैत्या इति आलपन् अपि इत्यालपन्नपि सुविश्वसितान् अतानीः इत्यालपन्नपि सुविश्वसितानतानीः विश्वयस्ते मयि कथं कुलटास्मि दैत्या इत्यालपन्नपि सुविश्वसितानतानीः विश्वस्यते मयि कथं कुलटास्मि दैत्या इत्यालपन्नपि सुविश्वसितानतानीः का त्वं मृगाक्षि विभजस्व सुधामिमामिति आरूढरागविवशान् अभियाचितोमून् विश्वस्यते मयि कथं कुलटास्मि दैत्या इत्यालपन्नपि सुविश्वसितानतानीः का त्वं मृगाक्षि विभजस्व सुधामिमामिति आरूढरागविवशान् अभियाचितोमून् विश्वस्यते मयि कथं कुलटास्मि दैत्या इत्यालपन्नपि सुविश्वसितानतानीः का त्वं मृगाक्षि विभजस्व सुधामिमामिति आरूढरागविवशान् अभियाचतोमून् विश्वस्यते मयि कथं कुलटास्मि दैत्या इत्यालपन्नपि सुविश्वसितानतानीः का त्वं मृगाक्षि विभजस्व सुधामिमामिति आरूढरागविवशान् अभियाचितोमून् विश्वस्यते मयि कथं कुलटास्मि दैत्या इत्यालपन्नपि सुविश्वसितानतानीः